शरणागतदीनार्त परित्राणपरायणे सर्वशक्ति हरे देवी नारायणी नमस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासोऽहमित्मत्वा क्षमस्व परमेश्वरि। आवाहनं न जानामि नैव जानामि तवार्चन पूजा चैव न जानामि क्षमस्व परमेश्वरि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे।